श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकत्रिंशः सर्गः। रामं चारमुखा सुवेलाचले प्राप्तं श्रुत्वा महोद्वेगः पौलस्त्यो मात्यैः समं मन्त्रयामास। तान् विसृज्य विद्युज्जिह्वेन मायाविना सह जानकीमुपसृत्य सबलस्तव भर्ता मया हत इति बोधयित्वा विद्युज्जिह्वेनानीतं रामस्य शिरस्ताम् अदर्शयच्च। ततो मूर्छितापि वैदेही त्रिजटया मायेयमिति बोधिता शुचं जहौ। ततस्तमः क्षोभ्यबलं लङ्कायां नृपदेशराः सुवेले राघवं शैले निविष्टं प्रत्यवेदयन्। ताराणां रावणः श्रुत्वा प्राप्तं रामं महाबलं जातोद्वेगोऽभवत् कञ्चित् सचिवान् इदमब्रवीत्। मन्त्रिणः शीघ्रमायान्तु सर्वे वैसु समाहिताः अयं नो मन्त्रकालो हि सम्प्राप्त इति राक्षसाः। तस्य तच्छासनं श्रुत्वा मन्त्रिणो अभ्यगमन्तु द्रुतं द्रुतं ततः स मन्त्रयामास राक्षसैः सचिवैः सह। मन्त्रयित्वा तुं दुर्दर्शः क्षमं यत् तदनन्तरं विसर्जयित्वा सचिवान् प्रविवेश स्वमालयं ततो राक्षसमादाय विद्युज्जिह्वं महाबलं मायाविनं महामायं प्राविशद्यत्र मैथिली। विद्युज्जिह्वं च मायायम् अब्रवीत् राक्षसाधिपः मे मोहयिष्यामहे सीतां मायया जनकात्मजां। शिरो मायामयं गृह्य राघवस्य निशाचर मां त्वं समुपतिष्ठस्व महच्च शशरं धनुः। एवमुक्तस्ततेत्याह विद्युज्जिह्वो निशाचरः दर्शयामास तां मायां सुप्रयुक्तां स रावणे। तस्य तुष्टोऽभवत् राजा प्रददौ च विभूषणम् अशोकवनिकायां च सीता दर्शनलालसः। नैरुता नामधिपतिः संविवेश महाबलः ततो दीनामदीनार्हां ददर्श धनदानुजः। अधोमुखीं शोकपरामुपविष्टां महीतले भर्तारं सम्मनुद्यान्तीन् अशोकवनिकां गताम्। उपास्यमानां घोराभि राक्षसीभिरदु द्वरतः उपसृत्य ततः सीतां प्रहर्षं नाम कीर्तयन्। इदं च वचनं द्रष्टुमुवाच जनकात्मजां। सान्त्वयमाना मया भद्रेयमाश्रित्य विमन्यसे करहन्ता सते भर्ता राघवः समरे हतः। छिन्नं ते सर्वथा मूलं दर्पश्च निहतो मया व्यसनेनात्मनः सीते मम भार्या भविष्यसि। विसृजयितां मतिं मूढे किं मृतेन करिष्यसि। भवस्व भद्रे भार्याणां सर्वासामीश्वरी मम अल्पपुण्ये निवृत्तार्थे मूढे पण्डितमानिनि। शृणु भर्तृवधं सीते घोरं वृत्रवधं यथा समायात समुद्रान्तं हन्तुं मां किल राघवः। वानरेन्द्र प्रणीतेन बलेन महता वृतः सन्निविष्ट समुद्रस्य पीड्य तीरमथोत्तरं बलेन महता रामो व्रजत् यस्तं दिवाकरे। अतः ध्वनिपरिश्रान्तम् अर्धरात्रे स्थितं बलं सुखसूक्तं समासाद्य चरितं प्रथमं चरैः।
तत्प्रहस्त प्रणीतेन बलेन महता मम बलमस्य हतं रात्रौ यत्र रामस्य लक्ष्मणः पट्टिशान् परिघान् शक्रान् रिष्टीन् दण्डान् महायुधान् बाणाजालानि शूलानि बास्वरान् कूटमुद्रगान् मुद्गरान् यष्टीश तोमरान् प्रासान् चक्राणि मुसलानि च उद्यम्योद्यम्य रक्षोभिर्वानरेषु निपातिताः अथ सुप्तस्य रामस्य प्रहस्तेन प्रमातिनाम् असक्तम् कृतहस्तेन शिरच्छिन्नम् महासिना विभीषण समुत्पत्य निगृहीतो यदृच्छया दिशम् प्राव्राजितसैन्यैः लक्ष्मण प्लवतो प्लवगैः सह सुग्रीवो ग्रीवया सीते भग्नया प्लवगातिपः निरस्तहनुकसीते हनुमान् राक्षसैर्हतः जाम्बवानात जानुभ्याम् उत्पतन् निहतो युधि पट्टिशैर्मह बहुशिच्छिन्नो निकृतः पादपो यथा मैन्दश्च द्विविदश्च चोभौ तौ वानरवरर्षभौ निःश्वसन्तौ रुदन्तौ च रुधिरेण परिवृतौ असिना व्यायतौ छिन्नौ मध्ये ह्यरिनिषूदनौ अनुश्रवनति मेदिन्यां फनसः फनसो यथा नाराचैर्बहुभिश्चिन्नः शते दर्यां दरीमुखः कुमुदस्तु महातेज निष्कूजन् यायकैर्हतः अङ्गदो मह बहुभिच्छिन्नः शरैरासाद्य राक्षसैः परितोर्रुधिरोद्वारी क्षितौ निपतितौ गदः हरयो मतिता नागै रजजालैस्तथा परे श्याला मृदितास्तच्च वायुवेगैरिवाम्बुधाम् प्रसृताश्च परे त्रस्ता हन्यमाना जगन्यतः अनुदुदास्तु रक्षोभि सिंहैरिव महाद्वीपाः सागरे पतिता केचिद् नगनमाश्रिताः वृक्षानुपारूढा वानरैर्व्यतिमिश्रिताः सागरस्य च तीरेषु शैलेषु च वनेषु च पिङ्गलास्ते विरूपाक्षै राक्षसै वडवो हताः एवं तव हतो भर्ता ससैन्यो मम सेनया क्षतजार्द्रं रजोत्वस्तम् इदं चास्याहृतं शिरः ततः परम दुर्दर्शो रावणो राक्षसेश्वरः सीतायामुपशृण्वत्यां राक्षसीमिदमब्रवीत् राक्षसं क्रूरकर्माणं विद्युज्जिह्वं समानय येन तद्राग रागवशिरः सङ्गामात् स्वयमाहृतं विद्युज्जिह्वस्तथा गृह्य शिरस्तशरासनं प्रणामं शिरसा कृत्वा रावणस्याग्रतस्थितः तमब्रवीत् ततो राजा रावणो राक्षसंस्थितं विद्युज्जिह्वं महाजिह्वं समीपपरिवर्तिनम् अग्रतः कुरु सीताया शीघ्रं दाशरथे शिरः अवस्थां पश्चिमां वर्तुः कृपणां साधु पश्यतु एवमुक्तं तु तद्रक्षः शिरस्तत् प्रिय दर्शनम् उपनिक्षिप्य सीताया क्षिप्रमन्तर दीयत रावणश्चापि चिक्षेप बास्वरं कार्मुकं महत् त्रिषु लोकेषु विख्यातं रामस्यैतदिति ब्रुवन् इदं तत्तव रामस्य कार्मुकं
जायमावृतम् इह प्रहस्तेनानीतम् तम् हत्वा निशिमानुषम् स विद्युज्जिह्वेन सहेन तच्छरो धनुष भूमौ विनिकीर्यमाणः विदेहराजस्य सुतां यशस्विनीं ततो ब्रवीतां भवमेव शानुगा। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकत्रिंशः सर्गः।